ड्रिवन। देखिए पूरा विश्लेषण इस शनिवार शाम 7 बजे सिर्फ डीडी न्यूज पर। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। प्रधानमंत्री नरेंद्र मोदी परिष्कारं प्रशासनस्य प्रतिबद्धतारूपं प्रतिपादितवान्। इकोनॉमिक टाइम्स वर्ल्ड लीडर्स फोरम इत्यत्र असौ कथितवान् भारतं वृद्धेः आशायाः च प्रमुखं केन्द्रम्। सिलीगुड़ी कॉरिडोर इत्यस्य सुरक्षायां प्रशासनस्य दृष्टिः। गृहमन्त्री अमित शाहः अद्य सिलीगुड़ी इत्यत्र सीमा सुरक्षायाः समीक्षा सम्बद्धस्य उच्चस्तरीयोपवेशनस्य कुर्यात् अध्यक्षताम्। भाजपेति दलस्य नवीनगणस्य प्रथमम् उपवेशनमद्य। नैर्वाचनिकरणनीत्या सह संघटने भवेत् मन्थनम्। सार्वजनिकजीवने प्रधानमन्त्रिणः 25-वर्षपूर्तिमालक्ष्य आयोक्ष्यमाणानां कार्यक्रमाणां भवेत् चर्चा। पश्चिमैशिया क्षेत्रे सततं वर्धमाने संघर्षे ईरान देशेन संयुक्तराज्यामेरिकादेशं प्रति सैन्यकार्याचरणपरं समाह्वानं प्रकाशितम्। संयुक्तराज्यामेरिकादेशेन इतिहासस्य सर्वतः कठोरार्थिक प्रतिबंधार्थं वचनविशेषः ख्यापितः। वर्ल्ड बैडमिंटन चैंपियनशिप इत्येतस्यां प्रतियोगितायां तृषा गायत्री इत्येते उपान्त्यचक्रे कुर्यातां स्पर्धाम्। विश्वप्रसिद्धेन चीन देशस्य शेंगशु टेन्निंग इत्यनयोः युगलेन सह भवेत् स्पर्धाद्वन्द्वम्। प्रधानमंत्री नरेंद्र मोदी नवदिल्ल्याम् आयोजिते इकोनॉमिक टाइम्स वर्ल्ड्स लीडर्स फोरम इत्याख्ये कार्यक्रमे संबोधनं कृतवान्। एतस्मिन् सम्मेलने ब्रिटेन देशस्य पूर्वप्रधानमन्त्री बोरिस जॉन्सन इत्येतं समेत्य विश्वनेतारः, शीर्षसमवायानां प्रमुखाः, नीतिनिर्मातारः च सम्मिलिताः आसन्। तत्र विकसितभारतार्थम्, आत्मनिर्भरभारतार्थं च प्रवर्तमानायां यात्रायां जायमानानां परिष्काराणां प्रधानमंत्री नरेंद्र मोदी सविस्तरं चर्चां कृतवान्। प्रधानमन्त्रीवर्यः परिष्कारक्रमम् इतोपि तीव्रीकर्तुं वचनविशेषं कार्यक्रमे ख्यापितवान्। असौ उक्तवान् प्राक्तनं प्रशासनं तु अधिकोत्पादने दण्डनीतिम् आचरति स्म। एतदवसरे प्रधानमन्त्री पीएम कुसुम, पीएम सूर्यघर इत्येतादृशीनां योजनानाम् उल्लेखमपि कृतवान्। सम्मेलनस्य विषयं युगपत् भविष्यम् इति आधृत्य प्रधानमन्त्रीवर्यः कथितवान् यत् विगतवर्षेषु वैश्विकस्थितेः अवलोकनेन एतद् ज्ञायते यत् कश्चिद् इच्छेत् न वा इच्छेत्, वस्तुतः प्रत्येकं देशस्य भविष्यं परस्परं सम्बद्धमस्ति इति। दुनिया में ग्रोथ को लेकर के कई तरह की चिंताएं हैं। दुनिया ने बड़ा भयंकर एक रूप देखा है इन दिनों। रिसोर्सेज का वेपनाइजेशन हो रहा है, अविश्वास का वातावरण विश्व के लिए अनेक नई चुनौतियां लेकर के आ रहा है। लेकिन ऐसे समय में भी दुनिया भारत को ग्रोथ और होप के ब्राइट स्पॉट के रूप में देख रही है। प्रधानमंत्री नरेंद्र मोदी अंतरिक्ष क्षेत्रस्य नवोद्यम समवायानां मुख्य कार्यपालकाधिकारिभिः संस्थापकैः च सह वार्तां विहितवान्। एतस्मिन् उपवेशने अंतरिक्षक्षेत्रे कार्यरताः 20संख्याकाः प्रमुखाः नैज समवायाः सम्मिलिताः अभवन्। स्काईरूट एरोस्पेस, अग्निकुल कॉस्मोस, पिक्सेल, ध्रुव स्पेस, गैलेक्सी आई इत्येतादृशाः समवायाः अत्र सम्मिलिताः सन्ति। एते समवायाः रॉकेट निर्माण, रीयूजेबल सेमी क्रायोजेनिक लॉन्च व्हीकल, एवियोनिक्स सैटेलाइट, आधुनिक प्रोपल्शन सिस्टम इत्येतादृशेषु क्षेत्रेषु कार्यरताः सन्ति। एतस्मिन् उपवेशने भारतस्य नैजक्षेत्रीयायाम् अंतरिक्षोद्योगपरं नूतनप्रवृद्धौ भविष्यसम्भावनासु च चर्चाः समभवन्।
प्रधानमंत्री मोदी तत्र अन्तरिक्षक्षेत्रीयसमवायान् निवेदितवान् यत् ते नूतनोपयोगान् विधाय सामान्यजनानां जीवनं सरलं कर्तुं प्रविधिनिर्माणं कुर्युः इति। गृहमन्त्री अमितशाहः पश्चिमबङ्गालराज्यस्य त्रिदिवसीययात्रायामस्ति। यात्राक्रमे अद्य गृहमन्त्री सिलिगुडी इत्यत्र सीमासुरक्षासमीक्षया सम्बद्धस्य उच्चस्तरीयसमुपवेशनस्य अध्यक्षतां कुर्यात्। तत्र समुपवेशने सीमासुरक्षायां सुरक्षाधिकारिभिः अथ राज्यप्रशासनस्य अधिकारिभिः सह च चर्चा जायेत। यात्राक्रमे अमितशाहः दार्जिलिंग इत्यस्य जनप्रतिनिधिभिः सह अपि सम्मिलेत्। भाजपेतिदलस्य राष्ट्रीय अध्यक्षस्य नितिन नवीनस्य नूतनगणस्य उद्घोषणायाः अनन्तरम् अद्य राष्ट्रीयमुख्यालये नवदिल्ल्यां महत्त्वभूतम् उपवेशनत्रयम् आयोजितं भवेत्। आदिनम् आयोक्ष्यमाणेषु त्रिषु उपवेशनेषु नूतनपदाधिकारिणां परिचयः, प्रधानमन्त्रिणः नरेन्द्रमोदिनः सार्वजनिकजीवने 25-वर्षपूर्त्यवसरे देशे आयोक्ष्यमाणेषु कार्यक्रमेषु अन्येषु सङ्घटनसम्बद्धेषु विषयेषु चर्चा जायेत। प्रथमम् उपवेशनं प्रातः 10 अपराह्णे 12 यावत् भवेत्। एतस्मिन् सत्रे राष्ट्रियाध्यक्षस्य नितिन नवीनस्य नूतनगणस्य सदस्यानाम् औपचारिकपरिचयः कारयिष्यते। द्वितीयम् उपवेशनं मोदी एट 25 इति कार्यक्रमम् आधृत्य भवेत्। तृतीयम् उपवेशनं च सायं 6 आयोजितं स्यात्। एतस्मिन् सत्रे नितिन नवीनं राष्ट्रीयपदाधिकारिणः च समेत्य सर्वे प्रदेशाध्यक्षाः अपि उपस्थिताः भवेयुः। पंजाब प्रदेशे प्रशासनविरोधिस्वरः पुनः तीव्रीभूतः अस्ति। तत्र राज्यस्य प्रशासनिककर्मचारिणाम् अथ निवृत्तिवेतनभोगिनां लम्बितयोः DADR इत्यनयोः धनसमर्पणसम्बद्धं वादप्रकरणं पंजाब हरियाणा इत्यनयोः उच्चन्यायालयं प्राप्तम्। उच्चन्यायालयः तावत् पंजाब प्रशासनं विरुध्य विहितायाम् अवमाननायाचिकायां विज्ञप्तिं कुर्वन् प्रशासनात् उत्तरं याचितवान् अस्ति। अथ वादश्रवणस्य अग्रिमदिनाङ्कः अक्टोबर मासस्य 27तमः दिनाङ्कः अस्ति। अवधेयमस्ति यत् DA इत्यस्य याचनां समाश्रित्य पंजाबराज्यस्य विभिन्नजनपदेषु कर्मचारिणां प्रदर्शनमपि सततं प्रवर्तमानमस्ति। तत्र कर्मचारिसङ्घटनानां कथनमस्ति यत् न्यायालयस्य स्पष्टनिर्देशेषु सत्यपि धनसमर्पणे विलम्बः तेषाम् अधिकाराणाम् उल्लङ्घनमस्ति इति। भारत-पाकिस्तान देशयोः राजनयसम्बद्धसङ्घर्षे विदेशमन्त्रालयेन कार्यजातमालक्ष्य भारतस्य पक्षता स्पष्टीकृता अस्ति। विदेशमन्त्रालयस्य प्रवक्ता रणधीर जायसवालः उक्तवान् यत् पाकिस्ताने भारतीयोच्चायोगस्य सम्मुखं पार्किंग अर्थात् निर्धारितयानस्थानाय कानिचित् संरचनारूपाणि अपवारितानि। एतस्मादेव भारतेनापि दिल्ल्यां पाकिस्तानस्य उच्चायोगस्य समीपस्थितानि वर्तमानानि स्थानानि अस्थायी संरचनारूपाणि अपवारितानि। यद्धि भारतेन समानुपातिकं कार्यजातमुक्तम्। पाकिस्तान में जो भारतीय उच्चायोग है उसके सामने से कुछ जो स्ट्रक्चर्स थे पार्किंग की सहूलियत के लिए उसको हटाया गया। इसके बावजूद कि हम लोगों ने उनसे अनुरोध किया कि इसको ना किया जाए, तो वो जब हो गया उसके बाद हम लोगों ने अपने रिस्पांस में एक प्रोपोर्शनेट एक्शन कह सकते हैं। उनके यहाँ पाकिस्तानी उच्चायोग यहाँ जो है उनके लेन में कुछ टेम्पररी स्ट्रक्चर्स थे जिसको हम लोगों ने उसको वहाँ से हटाया। विदेश मंत्रालयस्य प्रवक्ता रणधीरः जायसवालः द्वयोः वैदेशिक पताकायुतयोः पोतयोः अपि सूचनां प्रदत्तवान्। असौ उक्तवान् यत् उभयोः पोतयोः आहत्य 22 भारतीयनागरिकाः तत्र सदस्यत्वेन सन्ति। विदेशमन्त्रिणा उक्तं यत् विदेशमन्त्रालयः सम्बद्धाधिकारिणां सम्पर्के अस्ति अथ भारतीयनागरिकाणां सुरक्षां सुनिश्चेतुं सततं प्रयतते इति। विशाखापत्तनम इत्यत्र राष्ट्रीय स्वयंसेवक संघस्य 3 दिवसीया अखिल भारतीय समन्वयगोष्ठी सम्पन्ना। गुरिलोवा स्थिते विज्ञानविहारस्य आवासीय विद्यालय परिसरे सम्पन्ने एतस्मिन् उपवेशने समग्रदेशात् 39 संख्याकाः महिलाः समेत्य
षड्विंशत्यधिक-300 प्रतिनिधिभिः सहभागिता कृता। समुपवेशने सरसंघचालकं डॉ मोहन भागवतवर्यम् अथ सरकार्यवाहं दत्तात्रेय होसबाले इत्यमुं समेत्य विभिन्नसङ्घटनानां राष्ट्रीयपदाधिकारिणः उपस्थिताः भवन्। त्रिदिवसीय समुपवेशने देशस्य समाजस्य च वर्तमानस्थित्यां, सेवाकार्येषु, भविष्यसमाह्वानेषु, आगामिकार्ययोजनासु च विमर्शः सम्पन्नः। पश्चिमैशिया क्षेत्रे सततं वर्धमाने संघर्षे ईरान देशेन संयुक्तराज्यामेरिकादेशं प्रति सैन्यकार्याचरणपरं समाह्वानं प्रकाशितमस्ति। संयुक्तराज्यामेरिकादेशेन तावत् एतस्मिन् सन्दर्भे इतिहासस्य सर्वतः कठोरार्थिकप्रतिबन्धार्थं वचनविशेषः ख्यापितः अस्ति। वर्ल्ड बैडमिंटन चैंपियनशिप इत्येतस्यां प्रतियोगितायाम् अद्य महिलायुगलवर्गे भारतस्य त्रिषा जॉली, गायत्री गोपीचंद इत्यनयोः युगलं चीन देशस्य विश्वप्रसिद्धेन ल्यू शेंगशु अथ टेनलिंग इत्यनयोः युगलं विरुध्य क्रीडेत्। अवधेयम् अस्ति यत् भारतीयं युगलमिदं BWF वर्ल्ड चैंपियनशिप इत्येतस्यां प्रतियोगितायां महिला डबल्स इत्येतस्य पदकविजेत्री भारतस्य द्वितीययुगलत्वेन सिद्धम्। एतेन भारतीययुगलेन चीन देशस्य एव ज़ियाफ अथ झांग शुशिन इत्यनयोः युगलं पराजित्य इयं सफलता समर्जिता। प्रियाः वार्तावलीवीक्षकाः, संस्कृतजगतः प्रसिद्धस्य वार्तावलीकार्यक्रमस्य अभिनवाङ्कस्य प्रसारणम् अद्य सायं 7:30 DD न्यूज़ वाहिन्याम् अर्थात् अत्रैव स्यात्। एतस्य कार्यक्रमस्य पुनः प्रसारणं भवन्तः श्वः अर्थात् रविवासरे प्रातः 7:00 द्रष्टुं शक्नुवन्ति। पश्यन्तु कार्यक्रमेण सम्बद्धं प्रचारचलच्चित्रम्। बुधोभिधानं श्रवणं बुधेतरः ध्रुवं विदध्यात् विमुमुक्षुरात्मनः। एतत् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।